क्षण्णे पुरुषं जातमग्रतः तेन देवाय जन्द साध्यार्षयश्चके तस्मादिज्ञा सर्वहुतः सामान्यजज्ञरे चन्दागंसजज्ञरे तस्माद् यजुस्तस्मादजायत तस्मादश्वा जायन्त एकेजो भयादतः गावोहजज्ञरे तस्माज्जाता अजावयः यत्पुरुषं यततुः कथिता विकल्पयन् मुखं किमस्य गौ बाहो कावोरो बाधा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः पूर्वोदतस्य यद्वैशः पद्भ्यागं शूद्रो जायत चन्द्रमा मनसो जातः चक्षो सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्यादेदन्तरिक्षं शेष्णोद्योतमवर्तत पद्भ्याम्बो मृदशश्रोत्राद् तदा लोकागम् कल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमतस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वापि वदनि यथास्ते दादा पुरस्ताद्यमुदा जगार तमेवं विद्वानमृतः भवते नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमेजं देवाः तानि धर्माणि प्रथमान्यासन् ते गणागिं महिमानः सृजन्ते यत्र पूर्वेदाद्यासन्ति देवाः ॐ नमो नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्वा तद्दशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यं पुरामृतत्वस्तेजानः यदन्नेनातिरोगति